पुण्डरीकाक्षः शिवायाभ्यन्तरः शुचिः। पुण्डरीकाक्षः पुनातु, पुण्डरीकाक्षः पुनातु, पुण्डरीकाक्षः पुनातु। पवित्रं पापनाशनम् आपदं हर्ते नित्यं लक्ष्मी वसति सर्वदा। के हाथ में अच्छा अच्छा। उनका बिटिया हुई सिंगर के भाई हाँ करूँगा। हाँ पहुंच गया। आओ नाश्ता पहले। अग्निर्हवा मनवः सूरचक्षसो विश्वेनो देवा अवसा गमन्यः। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्ट्वागुं सस्तनूभिर्व्यसेमहि देवहितं यदायुः। शतमिन्नु शरदो अन्ति देवा, यत्रा न शक्रा जरसन्तनूनाम। पुत्रासो यत्र पितरो भवन्ति, मानो मध्या रिरिकतायुर्गन्तो। ॐ अदितिरद्यौरदितिरन्तरिक्ष मदितिर्माता स पिता स पुत्रः। विश्वे देवाः अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्। द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवीः शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि। यतो यतः समीहसे ततो नो अभयं कुरु। सन्नः कुरु प्रजाभ्यो अभयं नः पशुभ्यः। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ऋषिभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। ॐ भूर्भुवस्वः श्रीमन्महागणाधिपतये नमः। छोड़ दीजिए कलश, ले लीजिए उनका हाथ, उनका भी नहीं बढ़ा दीजिए। प्रेम को प्रेम चारों लक्ष्य जल। उनका बंद का बक्सा बंद कर दिए। ए भैया, अपना पसंद है। हाँ वही रहा तो माता जी के लगे थे, वो नहीं के लगे तो। तो सोना पहिनी जिनके पास सोना नहीं है वो जय जय जय। ॐ विष्णुर्विष्णुर्विष्णुः। श्रीमद्भगवते महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणो द्वितीयपरार्धे श्रीश्वेतवाराहे वैवस्वत मन्वन्तरे अष्टाविंशतितमे। कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भूर्लोके भारतवर्षखण्डे आर्यावर्तैकदेशान्तर्गतः मासानां मासोत्तमे आषाढमासे शुभे शुक्लपक्षे चतुर्दश्यां तिथौ शनिवासरे अपना अपना गोत्र ले लीजिए। अमुक नामा अमुक नाम गोत्रोत्पन्ना हम श्री स्मृति स्मृति पुराणोक्तः फल प्राप्त्यर्थः धर्म अर्थ काम मोक्ष चतुर्विधि सिद्ध्यर्थं दैहिक दैविक भौतिक त्रिविध ताप त्रिविध ताप निवृत्त्यर्थं व्यापारे लाभार्थं स्थिरलक्ष्मी प्राप्त्यर्थे श्री गुरु कृपा प्राप्त्यर्थम भगवान जी का नाम है श्री गायवीर महाराज सन्निधे अहम पूजनं करिष्ये। ठाकुर जी का शालिग्राम जी यहाँ पे शालिग्राम कहाँ है? बाबा शालिग्राम जी कहाँ है? शालिग्राम जी कहाँ है? શાલિગ્રામ ભગવાન મોડી માત ગઈ हाँ। બીજા બીજે अब जब जी माता लो पास में माता શાલિગ્રામ ભગવાન મંદિર पकड़ाओ नहीं ले लाओ माँ हो गए इनका चरणाम अच्छा इनको पहले भगवान से हटो बाबा।